श्रीत्रैलोक्यमङ्गलात्मकं नाम लक्ष्मी स्तोत्रम्। नमः कल्याणदे देवी नमोस्तु हरिवल्लभे, नमो भक्तिप्रिये देवी लक्ष्मी देवी नमोस्तुते, नमो मायागृहीतांगी नमोस्तु हरिवल्लभे, सर्वेश्वरि नमस्तुभ्यं लक्ष्मी देवी नमोस्तुते, महामाये विष्णुधर्म पत्नी रूपे हरिप्रिये, वाञ्छादात्री सुरेशानी लक्ष्मी देवी नमोस्तुते, उद्यत भानुसहस्राभे नयनत्रयभूषिते, रत्नाधारे सुरेशानी लक्ष्मी देवी नमोस्तुते, विचित्रवसने देवी भवदुःख विनाशिनी, कुचभारनते देवी लक्ष्मी देवी नमोस्तुते, साधकाभीष्टदे देवी अन्नदानरते नघे, विश्वानंदप्रदे मातर लक्ष्मी देवी नमोस्तुते, षट्कोण पद्म मध्यस्थे षडंग युवतीमये, ब्रह्माण्यादिस्वरूपे च लक्ष्मी देवी नमोस्तुते, देवी त्वं चंद्रवदने सर्वसाम्राज्यदायिनी, सर्वानंदकरे देवी लक्ष्मी देवी नमोस्तुते, पूजा काले पठेद्यस्तु स्तोत्रमेतत्समाहितः, तस्य गेहे स्थिरा लक्ष्मीर्जायते नात्र संशयः, प्रातः काले पठेद्यस्तु मंत्रपूजा पुरःसरं, तस्य चान्न समृद्धि स्यात् वर्धमानो दिने दिने, यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन, प्रकाशात् कार्यहानिः स्यात् तस्माद्यत्नेन गोपयेत्, त्रैलोक्यमङ्गलं नाम स्तोत्रमेतत् प्रकीर्तितं, ब्रह्मविद्यास्वरूपं च महेश्वर्यप्रदायकं, पठनाद्धारणान्मर्त्यस्त्रैलोक्यैश्वर्यवान् भवेत्, यद्धित्वा पठनात् देवाः सर्वैश्वर्यमवाप्नुयुः, ब्रह्मा विष्णुश्च रुद्रश्च धारणात् पठनाद्यतः, सृजत्यवतिहरत्येव कल्पे कल्पे पृथक् पृथक्, पुष्पाञ्जल्यष्टकं देव्यै मूलेनैव पठेत् ततः, युगकालकृतायास्तु पूजायाः फलमाप्नुयात्, प्रीतिमन्योन्यतः कृत्वा कमला निश्चला गृहे, वाणी वक्त्रे वसे तस्य सत्यं सत्यं न संशयः, अष्टोत्तरशतं चास्य पुरश्चर्या विधि स्मृतः, ऊर्जे विलिख्य गुलिकां स्वर्णस्थां धारयेद्यदि, कंठे वा दक्षिणे वाह्यौ सोऽपि सर्वतपोमयः, ब्रह्मास्त्रादीनि शस्त्राणि यद्गात्रं प्राप्य पार्वती, माल्यानि कौसुमान्येव भवन्त्येव न संशयः, अस्यापि पठनात् सद्यः कुबेरोऽपि धनाधिपः, इन्द्राद्यः सकला देवा धारणात् पठनाद्यतः, पुष्पाञ्जल्यष्टकं देव्यै मूलेनैव सुकृत् पठेत्, संवत्सरकृतायास्तु पूजायाः फलमाप्नुयात्, यो धारयति पुण्यात्मा त्रैलोक्यमङ्गलं त्विदं, स्तोत्रं तु परमं पुण्यं सोऽपि पुण्यवतां वरः, सर्वैश्वर्ययुतो भूत्वा त्रैलोक्य विजयी भवेत्, पुरुषो दक्षिणे बाहौ नारी वामभुजे तथा, ब्रह्मास्त्रादीनि शस्त्राणि नैव कृन्तन्ति तं जनं, पठेद्वा धारयेद्वापि यो नरो भक्ति तत्परः, एतत्तु स्तोत्रमज्ञात्वा योर्चये जगदीश्वरीं, दारिद्र्यं परमं प्राप्य सोचिरान् मृत्युमाप्नुयात्, यः पठेत् प्रातरुत्थाय सर्वतीर्थफलं लभेत्, यः पठेद्दुभयोः सन्ध्योत् तस्य विघ्नो न विद्यते, धारयेद्यः स्वदेहे तु तस्य विघ्नं न कुत्रचित्, भूतप्रेतपिशाचेभ्यो भयस्तस्य न विद्यते, रणे च राजद्वारे च सर्वत्र विजयी भवेत्, सर्वत्र पूजामाप्नोति देवी पुत्र इव क्षितौ, एतत् स्तोत्रं महापुण्यं
धर्मकामार्थसिद्धिदं यत्र तत्र न वक्तव्यं गोपितव्यं प्रयत्नतः गोपितं सर्वतन्त्रेषु सारात् सारं प्रकीर्तितं सर्वत्र सुलभा विद्या स्तोत्रमेतत् सुदुर्लभं शठाय भक्तिहीनाय निन्दकाय महेश्वरी न्यूनांगे अतिरिक्तांगे क्रूरे मिथ्याभिभाषिणे यत्र तत्र न वक्तव्यं मया तु परिभाषितं दत्त्वा तेभ्यो महेशानि नश्यन्ति सिद्धयः क्रमात् मंत्रः पराङ्मुखायान्ति शापं दत्त्वा सुदारुणम् अशुभं च भवेत् तस्य तस्माद्यत्नेन गोपयेत् गोरोचनां कुङ्कुमेन ऊर्जपत्रे महेश्वरी लिखित्वा शुभयोगे च ब्रह्मेन्द्रौ विद्रतौ यथा कुमारीं पूजयित्वा तु देवी सूक्तं निवेद्य च पठित्वा भोजयेद् विप्रान् धनवान् वेदपारगान् मासमेकं पठेद्यस्तु प्रत्यहं नियतः शुचिः दिवा भवेद् भविष्यासि रात्रौ भक्तिपरायणः तस्य सर्वार्थसिद्धिशात् सत्यसत्यं महेश्वरी षट्सहस्रप्रमाणेन प्रत्यहं प्रजपेत् सदा षण्मासैर्वा त्रिभिर्मासैः खेचरो भवति ध्रुवम् अपुत्रो लभते पुत्रम् अधनो धनवान् भवेत् अरोगी बलवास्तस्य राजा च दासतामियात् य एवं कुरुते धीमान् स एव कमलापतिः स एव श्रीमहादेवस्तस्य पत्नी हरिप्रिया बहुना किमिहोक्तेन स्तवस्यास्य प्रसादतः धर्मार्थकाममोक्षं च लभते नात्र संशयः इति ते कथितं देवी त्रैलोक्यमङ्गलाभिधां लक्ष्मीस्तोत्रं महापुण्यं संसारार्णवतारकं ऋजवे सुचरित्राय विष्णुभक्तिपराय च दातव्यं च प्रयत्नेन परमं गोपनं त्विदं नमः कल्याणदे देवी नमोस्तु हरिवल्लभे नमो भक्तप्रिये देवी लक्ष्मी देवी नमोस्तुते नमो मायागृहीतांगी नमोस्तु हरिवल्लभे सर्वेश्वरि नमस्तुभ्यं लक्ष्मी देवी नमोस्तुते महामाये विष्णुधर्मं पत्नी रूपे हरिप्रिये वाञ्छादात्री सुरेशानी लक्ष्मी देवी नमोस्तुते उद्यत भानुसहस्राभे नयनत्रयभूषिते रत्नाधारे सुरेशानी लक्ष्मी देवी नमोस्तुते विचित्रवसने देवी भवदुःख विनाशिनी कुचभारनते देवी लक्ष्मी देवी नमोस्तुते साधकाभीष्टदे देवी अन्नदानरते नघे विश्वानंदप्रदे मातर लक्ष्मी देवी नमोस्तुते षट्कोण पद्म मध्यस्थे षडंग युवतीमये ब्रह्माण्यादिस्वरूपे च लक्ष्मी देवी नमोस्तुते देवी त्वं चंद्रवदने सर्वसाम्राज्यदायिनी सर्वानंदकरे देवी लक्ष्मी देवी नमोस्तुते पूजा काले पठेद्यस्तु स्तोत्रमेतत्समाहितः तस्य गेहे स्थिरा लक्ष्मीर्जायते नात्र संशयः प्रातः काले पठेद्यस्तु मंत्रपूजा पुरःसरं तस्य चान्न समृद्धि स्यात् वर्धमानो दिने दिने यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन प्रकाशात् कार्यहानिः स्यात् तस्माद्यत्नेन गोपयेत् त्रैलोक्यमङ्गलं नाम स्तोत्रमेतत् प्रकीर्तितं ब्रह्मविद्यास्वरूपं च महेश्वर्यप्रदायकं पठनाद्धारणान्मर्त्यस्त्रैलोक्यैश्वर्यवान् भवेत् यद्धित्वा पठनात् देवाः सर्वैश्वर्यमवाप्नुयुः ब्रह्मा विष्णुश्च रुद्रश्च धारणात् पठनाद्यतः सृजत्यवतिहरत्येव कल्पे कल्पे पृथक् पृथक्
पुष्पाञ्जल्यष्टकं देव्यै मूलेनैव पठेत् ततः युगकालकृतायास्तु पूजायाः फलमाप्नुयात्। प्रीतिमन्योन्यतः कृत्वा कमला निश्चला गृहे वाणी वक्त्रे वसेत् तस्य सत्यं सत्यं न संशयः। अष्टोत्तरशतं चास्य पुरश्चर्या विधि स्मृतः ऊर्जे विलिख्य गुलिकां स्वर्णस्थां धारयेद्यदि कंठे वा दक्षिणे वा ह्यौ सोऽपि सर्वतपोमयः। ब्रह्मास्त्रादीनि शस्त्राणि यद्गात्रं प्राप्य पार्वती माल्यानि कौसुमान्येव भवन्त्येव न संशयः। अस्यापि पठनात् सद्यः कुबेरोऽपि धनाधिपः इन्द्राद्यः सकला देवा धारणात् पठनाद्यतः। पुष्पाञ्जल्यष्टकं देव्यै मूलेनैव सुकृत् पठेत् संवत्सरकृतायास्तु पूजायाः फलमाप्नुयात्। यो धारयति पुण्यात्मा त्रैलोक्यमङ्गलं त्विदं स्तोत्रं तु परमं पुण्यं सोऽपि पुण्यवतां वरः। सर्वैश्वर्ययुतो भूत्वा त्रैलोक्य विजयी भवेत् पुरुषो दक्षिणे बाहौ नारी वामभुजे तथा। ब्रह्मास्त्रादीनि शस्त्राणि नैव कृन्तन्ति तं जनं पठेद्वा धारयेद्वापि यो नरो भक्ति तत्परः। एतत्तु स्तोत्रमज्ञात्वा योर्चये जगदीश्वरीं दारिद्र्यं परमं प्राप्य सोचिरान् मृत्युमाप्नुयात्। यः पठेत् प्रातरुत्थाय सर्वतीर्थफलं लभेत्। यः पठेद्दुभयोः सन्ध्योत् तस्य विघ्नो न विद्यते। धारयेद्यः स्वदेहे तु तस्य विघ्नं न कुत्रचित्। भूतप्रेतपिशाचेभ्यो भयस्तस्य न विद्यते। रणे च राजद्वारे च सर्वत्र विजयी भवेत्। सर्वत्र पूजामाप्नोति देवी पुत्र इवक्षितौ। एतत् स्तोत्रं महापुण्यं धर्मकामार्थसिद्धिदं यत्र तत्र न वक्तव्यं गोपितव्यं प्रयत्नतः। गोपितं सर्वतन्त्रेषु सारात् सारं प्रकीर्तितं सर्वत्र सुलभा विद्या स्तोत्रमेतत् सुदुर्लभं। शठाय भक्तिहीनाय निन्दकाय महेश्वरी न्यूनाङ्गे अतिरिक्ताङ्गे क्रूरे मिथ्याभिभाषिणे यत्र तत्र न वक्तव्यं मया तु परिभाषितं। दत्त्वा तेभ्यो महेशानि नश्यन्ति सिद्धयः क्रमात्। मन्त्रः पराङ्मुखायान्ति शापं दत्त्वा सुदारुणम्। अशुभं च भवेत् तस्य तस्माद्यत्नेन गोपयेत्। गोरोचनां कुङ्कुमेन ऊर्जपत्रे महेश्वरी लिखित्वा शुभयोगे च ब्रह्मेन्द्रौ विद्रतौ यथा। कुमारीं पूजयित्वा तु देवी सूक्तं निवेद्य च पठित्वा भोजयेद् विप्रान् धनवान् वेदपारगान्। मासमेकं पठेद्यस्तु प्रत्यहं नियतः शुचिः। दिवा भवेद् भविष्यासि रात्रौ भक्तिपरायणः। तस्य सर्वार्थसिद्धिशात् सत्यसत्यं महेश्वरी। षट्सहस्रप्रमाणेन प्रत्यहं प्रजपेत् सदा। षण्मासैर्वा त्रिभिर्मासैः खेचरो भवति ध्रुवम्। अपुत्रो लभते पुत्रम् अधनो धनवान् भवेत्। अरोगी बलवास्तस्य राजा च दासतामियात्। य एवं कुरुते धीमान् स एव कमलापतिः। स एव श्रीमहादेवस्तस्य पत्नी हरिप्रिया। बहुना किमिहोक्तेन स्तवस्यास्य प्रसादतः। धर्मार्थकाममोक्षं च लभते नात्र संशयः। इति ते कथितं देवी त्रैलोक्यमङ्गलाभिधां। लक्ष्मीस्तोत्रं महापुण्यं संसारार्णवतारकं। ऋजवे सुचरित्राय विष्णुभक्तिपराय च दातव्यं च प्रयत्नेन परमं गोपनं त्विदं। नमः कल्याणदे देवी नमोस्तु हरिवल्लभे। नमो भक्तिप्रिये देवी लक्ष्मी देवी नमोस्तुते।
नमो मायागृहीताङ्गी नमोऽस्तु हरिवल्लभे सर्वेश्वरि नमस्तुभ्यं लक्ष्मी देवी नमोऽस्तु ते महामाये विष्णुधर्म पत्नी रूपे हरिप्रिये वाञ्छादात्री सुरेशानी लक्ष्मी देवी नमोऽस्तु ते उद्यद्भानुसहस्राभे नयनत्रयभूषिते रत्नाधारे सुरेशानी लक्ष्मी देवी नमोऽस्तु ते विचित्रवसने देवी भवदुःख विनाशिनी कुचभारनते देवी लक्ष्मी देवी नमोऽस्तु ते साधकाभीष्टदे देवी अन्नदानरते नघे विश्वानन्दप्रदे मातर लक्ष्मी देवी नमोऽस्तु ते षट्कोण पद्म मध्यस्थे षडंग युवतीमये ब्रह्माण्यादिस्वरूपे च लक्ष्मी देवी नमोऽस्तु ते देवी त्वं चन्द्रवदने सर्वसाम्राज्यदायिनी सर्वानन्दकरे देवी लक्ष्मी देवी नमोऽस्तु ते पूजा काले पठेद्यस्तु स्तोत्रमेतत्समाहितः तस्य गेहे स्थिरा लक्ष्मीर्जायते नात्र संशयः प्रातः काले पठेद्यस्तु मंत्रपूजा पुरःसरं तस्य चान्न समृद्धि स्यात् वर्धमानो दिने दिने यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन प्रकाशात् कार्यहानिः स्यात् तस्माद्यत्नेन गोपयेत् त्रैलोक्यमङ्गलं नाम स्तोत्रमेतत् प्रकीर्तितं ब्रह्मविद्यास्वरूपं च महेश्वर्यप्रदायकं पठनाद्धारणान्मर्त्यस्त्रैलोक्यैश्वर्यवान् भवेत् यद्धित्वा पठनाद्देवाः सर्वैश्वर्यमवाप्नुयुः ब्रह्मा विष्णुश्च रुद्रश्च धारणात् पठनाद्यतः सृजत्यवतिहरत्येव कल्पे कल्पे पृथक् पृथक् पुष्पाञ्जल्यष्टकं देव्यै मूलेनैव पठेत्ततः युगकालकृतायास्तु पूजायाः फलमाप्नुयात् प्रीतिमन्योन्यतः कृत्वा कमला निश्चला गृहे वाणी वक्त्रे वसेत् तस्य सत्यं सत्यं न संशयः अष्टोत्तरशतं चास्य पुरश्चर्या विधि स्मृतः ऊर्जे विलिख्य गुलिकां स्वर्णस्थां धारयेद्यदि कंठे वा दक्षिणे वाह्यौ सोऽपि सर्वतपोमयः ब्रह्मास्त्रादीनि शस्त्राणि यद्गात्रं प्राप्य पार्वती माल्यानि कौसुमान्येव भवन्त्येव न संशयः अस्यापि पठनात् सद्यः कुबेरोऽपि धनाधिपः इन्द्राद्यः सकला देवा धारणात् पठनाद्यतः पुष्पाञ्जल्यष्टकं देव्यै मूलेनैव सुकृत् पठेत् संवत्सरकृतायास्तु पूजायाः फलमाप्नुयात् यो धारयति पुण्यात्मा त्रैलोक्यमङ्गलं त्विदं स्तोत्रं तु परमं पुण्यं सोऽपि पुण्यवतां वरः सर्वैश्वर्ययुतो भूत्वा त्रैलोक्य विजयी भवेत् पुरुषो दक्षिणे बाहौ नारी वामभुजे तथा ब्रह्मास्त्रादीनि शस्त्राणि नैव कृन्तन्ति तं जनं पठेद्वा धारयेद्वापि यो नरो भक्ति तत्परः एतत्तु स्तोत्रमज्ञात्वा योर्चये जगदीश्वरीं दारिद्र्यं परमं प्राप्य सोचिरान् मृत्युमाप्नुयात् यः पठेत् प्रातरुत्थाय सर्वतीर्थफलं लभेत् यः पठेद्दुभयोः सन्ध्योत् तस्य विघ्नो न विद्यते धारयेद्यः स्वदेहे तु तस्य विघ्नं न कुत्रचित् भूतप्रेतपिशाचेभ्यो भयस्तस्य न विद्यते रणे च राजद्वारे च सर्वत्र विजयी भवेत् सर्वत्र पूजामाप्नोति देवी पुत्र इवक्षितौ एतत् स्तोत्रं महापुण्यं धर्मकामार्थसिद्धिदं यत्र तत्र न वक्तव्यं गोपितव्यं प्रयत्नतः
गोपितं सर्वतन्त्रेषु सारात् सारं प्रकीर्तितं सर्वत्र सुलभा विद्या स्तोत्रमेतत् सुदुर्लभं शठाय भक्तिहीनाय निन्दकाय महेश्वरी न्यूनांगे अतिरिक्तांगे क्रूरे मिथ्याभिभाषिणे यत्र तत्र न वक्तव्यं मया तु परिभाषितं दत्त्वा तेभ्यो महेशानि नश्यन्ति सिद्धयः क्रमात् मंत्रः पराङ्मुखा यान्ति शापं दत्त्वा सुदारुणम् अशुभं च भवेत् तस्य तस्माद्यत्नेन गोपयेत् गोरोचनां कुङ्कुमेन ऊर्जपत्रे महेश्वरी लिखित्वा शुभयोगे च ब्रह्मेन्द्रौ विद्रतौ यथा कुमारीं पूजयित्वा तु देवी सूक्तं निवेद्य च पठित्वा भोजयेद् विप्रान् धनवान् वेदपारगान् मासमेकं पठेद्यस्तु प्रत्यहं नियतः शुचिः दिवा भवेद् भविष्यासि रात्रौ भक्तिपरायणः तस्य सर्वार्थ सिद्धिशात् सत्य सत्यं महेश्वरी षट्सहस्र प्रमाणेन प्रत्यहं प्रजपेत् सदा षण्मासैर्वा त्रिभिर्मासैः खेचरो भवति ध्रुवम् अपुत्रो लभते पुत्रम् अधनो धनवान् भवेत् अरोगी बलवास्तस्य राजा च दासतामियात् य एवं कुरुते धीमान् स एव कमलापतिः स एव श्रीमहादेवस्तस्य पत्नी हरिप्रिया बहुना किमिहोक्तेन स्तवस्यास्य प्रसादतः धर्मार्थकाममोक्षं च लभते नात्र संशयः इति ते कथितं देवी त्रैलोक्यमङ्गलाभिधां लक्ष्मीस्तोत्रं महापुण्यं संसारार्णवतारकं ऋजवे सुचरित्राय विष्णुभक्तिपराय च दातव्यं च प्रयत्नेन परमं गोपनं त्विदं नमः कल्याणदे देवी नमोस्तु हरिवल्लभे नमो भक्तिप्रिये देवी लक्ष्मी देवी नमोस्तुते नमो मायागृहीतांगी नमोस्तु हरिवल्लभे सर्वेश्वरि नमस्तुभ्यं लक्ष्मी देवी नमोस्तुते महामाये विष्णुधर्मं पत्नी रूपे हरिप्रिये वाञ्छादात्री सुरेशानी लक्ष्मी देवी नमोस्तुते उद्यद्भानुसहस्राभे नयनत्रयभूषिते रत्नाधारे सुरेशानी लक्ष्मी देवी नमोस्तुते विचित्रवसने देवी भवदुःख विनाशिनी कुचभारनते देवी लक्ष्मी देवी नमोस्तुते साधकाभीष्टदे देवी अन्नदानरते नघे विश्वानंदप्रदे मातर लक्ष्मी देवी नमोस्तुते षट्कोण पद्म मध्यस्थे षडंग युवतीमये ब्रह्माण्यादि स्वरूपे च लक्ष्मी देवी नमोस्तुते देवी त्वं चंद्रवदने सर्वसाम्राज्यदायिनी सर्वानंदकरे देवी लक्ष्मी देवी नमोस्तुते पूजा काले पठेद्यस्तु स्तोत्रमेतत् समाहितः तस्य गेहे स्थिरा लक्ष्मीर् जायते नात्र संशयः प्रातः काले पठेद्यस्तु मंत्र पूजा पुरःसरं तस्य चान्न समृद्धि स्यात् वर्धमानो दिने दिने यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन प्रकाशात् कार्यहानिः स्यात् तस्माद्यत्नेन गोपयेत् त्रैलोक्यमङ्गलं नाम स्तोत्रमेतत् प्रकीर्तितं ब्रह्मविद्यास्वरूपं च महेश्वर्यप्रदायकं पठनाद्धारणान्मर्त्यस्त्रैलोक्यैश्वर्यवान् भवेत् यद्रित्वा पठनाद्देवाः सर्वैश्वर्यमवाप्नुयुः ब्रह्मा विष्णुश्च रुद्रश्च धारणात् पठनाद्यतः सृजत्यवतिहरत्येव कल्पे कल्पे पृथक् पृथक् पुष्पाञ्जल्यष्टकं देव्यै मूलेनैव पठेत् ततः युगकालकृतायास्तु पूजायाः फलमाप्नुयात्
प्रीतिमन्योन्यतः कृत्वा कमला निश्चला गृहे वाणी वक्त्रे वसे तस्य सत्यं सत्यं न संशयः अष्टोत्तरशतं पुरश्चर्या विधि स्मृतः ऊर्जे विलिख्य गुलिकां स्वर्णस्थां धारयेद्यदि कंठे वा दक्षिणे वा ह्यौ सोऽपि सर्वतपोमयः ब्रह्मास्त्रादीनि शस्त्राणि यद्गात्रं प्राप्य पार्वती माल्यानि कौसुमान्येव भवन्त्येव न संशयः अस्यापि पठनात् सद्यः कुबेरोऽपि धनाधिपः इन्द्राद्यः सकला देवा धारणात् पठनाद्यतः पुष्पाञ्जल्यष्टकं देव्यै मूलेनैव सुकृत पठेत् संवत्सरकृतायास्तु पूजायाः फलमाप्नुयात् यो धारयति पुण्यात्मा त्रैलोक्यमङ्गलं त्विदं स्तोत्रं तु परमं पुण्यं सोऽपि पुण्यवतां वरः सर्वैश्वर्ययुतो भूत्वा त्रैलोक्य विजयी भवेत् पुरुषो दक्षिणे बाहौ नारी वामभुजे तथा ब्रह्मास्त्रादीनि शस्त्राणि नैव कृन्तन्ति तं जनं पठेद्वा धारयेद्वापि यो नरो भक्ति तत्परः एतत्तु स्तोत्रमज्ञात्वा योर्चये जगदीश्वरीं दारिद्र्यं परमं प्राप्य सोचिरान् मृत्युमाप्नुयात् यः पठेत् प्रातरुत्थाय सर्वतीर्थफलं लभेत् यः पठेद्दुभयोः सन्ध्योत् तस्य विघ्नो न विद्यते धारयेद्यः स्वदेहे तु तस्य विघ्नं न कुत्रचित् भूतप्रेतपिशाचेभ्यो भयस्तस्य न विद्यते रणे च राजद्वारे च सर्वत्र विजयी भवेत् सर्वत्र पूजामाप्नोति देवी पुत्र इवक्षितौ एतत् स्तोत्रं महापुण्यं धर्मकामार्थसिद्धिदं यत्र तत्र न वक्तव्यं गोपितव्यं प्रयत्नतः गोपितं सर्वतन्त्रेषु सारात् सारं प्रकीर्तितं सर्वत्र सुलभा विद्या स्तोत्रमेतत् सुदुर्लभं शठाय भक्तिहीनाय निन्दकाय महेश्वरी न्यूनाङ्गे अतिरिक्ताङ्गे क्रूरे मिथ्याभिभाषिणे यत्र तत्र न वक्तव्यं मया तु परिभाषितं दत्त्वा तेभ्यो महेशानि नश्यन्ति सिद्धयः क्रमात् मन्त्रः पराङ्मुखा यान्ति शापं दत्त्वा सुदारुणम् अशुभं च भवेत् तस्य तस्माद्यत्नेन गोपयेत् गोरोचनां कुङ्कुमेन ऊर्जपत्रे महेश्वरी लिखित्वा शुभयोगे च ब्रह्मेन्द्रौ विद्रतौ यथा कुमारीं पूजयित्वा तु देवी सूक्तं निवेद्य च पठित्वा भोजयेद् विप्रान् धनवान् वेदपारगान् मासमेकं पठेद्यस्तु प्रत्यहं नियतः शुचिः दिवा भवेद् भविष्यासि रात्रौ भक्तिपरायणः तस्य सर्वार्थसिद्धिशात् सत्यसत्यं महेश्वरी षट्सहस्रप्रमाणेन प्रत्यहं प्रजपेत् सदा षण्मासैर्वा त्रिभिर्मासैः खेचरो भवति ध्रुवम् अपुत्रो लभते पुत्रम् अधनो धनवान् भवेत् अरोगी बलवास्तस्य राजा च दासतामियात् य एवं कुरुते धीमान् स एव कमलापतिः स एव श्रीमहादेवस्तस्य पत्नी हरिप्रिया बहुना किमिहोक्तेन स्तवस्यास्य प्रसादतः धर्मार्थकाममोक्षं च लभते नात्र संशयः इति ते कथितं देवी त्रैलोक्यमङ्गलाभिधां लक्ष्मीस्तोत्रं महापुण्यं संसारार्णवतारकं ऋजवे सुचरित्राय विष्णुभक्तिपराय च दातव्यं च प्रयत्नेन परमं गोपनं त्विदं नमः कल्याणदे देवी नमोस्तु हरिवल्लभे नमो भक्तिप्रिये देवी लक्ष्मी देवी नमोस्तु ते नमो मायागृहीताङ्गी नमोस्तु हरिवल्लभे सर्वेश्वरि नमस्तुभ्यं लक्ष्मी देवी नमोस्तु ते
महामाये विष्णुधर्म पत्नी रूपे हरिप्रिये वाञ्छादात्री सुरेशानी लक्ष्मी देवी नमोस्तुते। उद्यत भानुसहस्राभे नयनत्रयभूषिते रत्नाधारे सुरेशानी लक्ष्मी देवी नमोस्तुते। विचित्रवसने देवी भवदुःख विनाशिनी कुचभारनते देवी लक्ष्मी देवी नमोस्तुते। साधकाभीष्टदे देवी अन्नदानरते नघे विश्वानंदप्रदे मातर लक्ष्मी देवी नमोस्तुते। षट्कोण पद्म मध्यस्थे षडंग युवतीमये ब्रह्माण्यादिस्वरूपे च लक्ष्मी देवी नमोस्तुते। देवी त्वं चंद्रवदने सर्वसाम्राज्यदायिनी सर्वानंदकरे देवी लक्ष्मी देवी नमोस्तुते। पूजा काले पठेद्यस्तु स्तोत्रमेतत्समाहितः तस्य गेहे स्थिरा लक्ष्मीर् जायते नात्र संशयः। प्रातः काले पठेद्यस्तु मंत्रपूजा पुरःसरं तस्य चान्न समृद्धि स्यात् वर्धमानो दिने दिने। यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन प्रकाशात् कार्यहानिः स्यात् तस्माद्यत्नेन गोपयेत्। त्रैलोक्यमङ्गलं नाम स्तोत्रमेतत् प्रकीर्तितं ब्रह्मविद्यास्वरूपं च महेश्वर्यप्रदायकं। पठनाद्धारणान्मर्त्यस्त्रैलोक्यैश्वर्यवान् भवेत् यद्धित्वा पठनाद्देवाः सर्वैश्वर्यमवाप्नुयुः। ब्रह्मा विष्णुश्च रुद्रश्च धारणात् पठनाद्यतः सृजत्यवतिहरत्येव कल्पे कल्पे पृथक् पृथक्। पुष्पाञ्जल्यष्टकं देव्यै मूलेनैव पठेत्ततः युगकालकृतायास्तु पूजायाः फलमाप्नुयात्। प्रीतिमन्योन्यतः कृत्वा कमला निश्चला गृहे वाणी वक्त्रे वसेत् तस्य सत्यं सत्यं न संशयः। अष्टोत्तरशतं चास्य पुरश्चर्या विधि स्मृतः ऊर्जे विलिख्य गुलिकां स्वर्णस्थां धारयेद्यदि कंठे वा दक्षिणे वा ह्यौ सोऽपि सर्वतपोमयः। ब्रह्मास्त्रादीनि शस्त्राणि यद्गात्रं प्राप्य पार्वती माल्यानि कौसुमान्येव भवन्त्येव न संशयः। अस्यापि पठनात् सद्यः कुबेरोऽपि धनाधिपः इन्द्राद्यः सकला देवा धारणात् पठनाद्यतः। पुष्पाञ्जल्यष्टकं देव्यै मूलेनैव सुकृत् पठेत् संवत्सरकृतायास्तु पूजायाः फलमाप्नुयात्। यो धारयति पुण्यात्मा त्रैलोक्यमङ्गलं त्विदं स्तोत्रं तु परमं पुण्यं सोऽपि पुण्यवतां वरः। सर्वैश्वर्ययुतो भूत्वा त्रैलोक्य विजयी भवेत् पुरुषो दक्षिणे बाहौ नारी वामभुजे तथा। ब्रह्मास्त्रादीनि शस्त्राणि नैव कृन्तन्ति तं जनं पठेद्वा धारयेद्वापि यो नरो भक्ति तत्परः। एतत्तु स्तोत्रमज्ञात्वा योर्चये जगदीश्वरीं दारिद्र्यं परमं प्राप्य सोचिरान् मृत्युमाप्नुयात्। यः पठेत् प्रातरुत्थाय सर्वतीर्थफलं लभेत् यः पठेद्दुभयोः सन्ध्योत् तस्य विघ्नो न विद्यते। धारयेद्यः स्वदेहे तु तस्य विघ्नं न कुत्रचित् भूतप्रेतपिशाचेभ्यो भयस्तस्य न विद्यते। रणे च राजद्वारे च सर्वत्र विजयी भवेत् सर्वत्र पूजामाप्नोति देवी पुत्र इवक्षितौ। एतत् स्तोत्रं महापुण्यं धर्मकामार्थसिद्धिदं यत्र तत्र न वक्तव्यं गोपितव्यं प्रयत्नतः। गोपितं सर्वतन्त्रेषु सारात् सारं प्रकीर्तितं सर्वत्र सुलभा विद्या स्तोत्रमेतत् सुदुर्लभं। शठाय भक्तिहीनाय निन्दकाय महेश्वरी न्यूनांगे अतिरिक्तांगे क्रूरे मिथ्याभिभाषिणे
यत्र तत्र न वक्तव्यं मया तु परिभाषितं दत्त्वा तेभ्यो महेशानि नश्यन्ति सिद्धयः क्रमात् मन्त्रः पराङ्मुखा यान्ति शापं दत्त्वा सुदारुणम् अशुभं च भवेत् तस्य तस्माद्यत्नेन गोपयेत् गोरोचनां कुङ्कुमेन ऊर्जपत्रे महेश्वरी लिखित्वा शुभयोगे च ब्रह्मेन्द्रौ विद्रतौ यथा कुमारीं पूजयित्वा तु देवी सूक्तं निवेद्य च पठित्वा भोजयेद् विप्रान् धनवान् वेदपारगान् मासमेकं पठेद्यस्तु प्रत्यहं नियतः शुचिः दिवा भवेद् भविष्यासि रात्रौ भक्तिपरायणः तस्य सर्वार्थसिद्धिशात् सत्यसत्यं महेश्वरी षट्सहस्रप्रमाणेन प्रत्यहं प्रजपेत् सदा षण्मासैर्वा त्रिभिर्मासैः खेचरो भवति ध्रुवम् अपुत्रो लभते पुत्रम् अधनो धनवान् भवेत् अरोगी बलवास्तस्य राजा च दासतामियात् य एवं कुरुते धीमान् स एव कमलापतिः स एव श्रीमहादेवस्तस्य पत्नी हरिप्रिया बहुना किमिहोक्तेन स्तवस्यास्य प्रसादतः धर्मार्थकाममोक्षं च लभते नात्र संशयः इति ते कथितं देवी त्रैलोक्यमङ्गलाभिधां लक्ष्मीस्तोत्रं महापुण्यं संसारार्णवतारकं ऋजवे सुचरित्राय विष्णुभक्तिपराय च दातव्यं च प्रयत्नेन परमं गोपनं त्विदं नमः कल्याणदे देवी नमोस्तु हरिवल्लभे नमो भक्तिप्रिये देवी लक्ष्मी देवी नमोस्तुते नमो मायागृहीतांगी नमोस्तु हरिवल्लभे सर्वेश्वरि नमस्तुभ्यं लक्ष्मी देवी नमोस्तुते महामाये विष्णुधर्म पत्नी रूपे हरिप्रिये वाञ्छादात्री सुरेशानी लक्ष्मी देवी नमोस्तुते उद्यद्भानुसहस्राभे नयनत्रयभूषिते रत्नाधारे सुरेशानी लक्ष्मी देवी नमोस्तुते विचित्रवसने देवी भवदुःख विनाशिनी कुचभारनते देवी लक्ष्मी देवी नमोस्तुते साधकाभीष्टदे देवी अन्नदानरते नघे विश्वानंदप्रदे मातर लक्ष्मी देवी नमोस्तुते षट्कोण पद्म मध्यस्थे षडंग युवतीमये ब्रह्माण्यादिस्वरूपे च लक्ष्मी देवी नमोस्तुते देवी त्वं चंद्रवदने सर्वसाम्राज्यदायिनी सर्वानंदकरे देवी लक्ष्मी देवी नमोस्तुते पूजा काले पठेद्यस्तु स्तोत्रमेतत्समाहितः तस्य गेहे स्थिरा लक्ष्मीर्जायते नात्र संशयः प्रातः काले पठेद्यस्तु मंत्रपूजा पुरःसरं तस्य चान्न समृद्धि स्यात् वर्धमानो दिने दिने यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन प्रकाशात् कार्यहानिः स्यात् तस्माद्यत्नेन गोपयेत् त्रैलोक्यमङ्गलं नाम स्तोत्रमेतत् प्रकीर्तितं ब्रह्मविद्यास्वरूपं च महेश्वर्यप्रदायकं पठनाद्धारणान्मर्त्यस्त्रैलोक्यैश्वर्यवान् भवेत् यद्रित्वा पठनाद्देवाः सर्वैश्वर्यमवाप्नुयुः ब्रह्मा विष्णुश्च रुद्रश्च धारणात् पठनाद्यतः सृजत्यवतिहरत्येव कल्पे कल्पे पृथक् पृथक् पुष्पाञ्जल्यष्टकं देव्यै मूलेनैव पठेत्ततः युगकालकृतायास्तु पूजायाः फलमाप्नुयात् प्रीतिमन्योन्यतः कृत्वा कमला निश्चला गृहे वाणी वक्त्रे वसेत् तस्य सत्यं सत्यं न संशयः अष्टोत्तरशतं चास्य पुरश्चर्या विधि स्मृतः ऊर्जे विलिख्य गुलिकां स्वर्णस्थां धारयेद्यदि
कंठे वा दक्षिणे वा ह्यौ सोऽपि सर्वतपोमयः ब्रह्मास्त्रादीनि शस्त्राणि यद्गात्रं प्राप्य पार्वती माल्यानि कौसुमान्येव भवन्त्येव न संशयः अस्यापि पठनात् सद्यः कुबेरोऽपि धनाधिपः इन्द्राद्यः सकला देवा धारणात् पठनाद्यतः पुष्पाञ्जल्यष्टकं देव्यै मूलेनैव सुकृत पठेत् संवत्सरकृतायास्तु पूजायाः फलमाप्नुयात् यो धारयति पुण्यात्मा त्रैलोक्यमङ्गलं त्विदं स्तोत्रं तु परमं पुण्यं सोऽपि पुण्यवतां वरः सर्वैश्वर्ययुतो भूत्वा त्रैलोक्य विजयी भवेत् पुरुषो दक्षिणे बाहौ नारी वामभुजे तथा ब्रह्मास्त्रादीनि शस्त्राणि नैव कृन्तन्ति तं जनं पठेद्वा धारयेद्वापि यो नरो भक्ति तत्परः एतत्तु स्तोत्रमज्ञात्वा योर्चये जगदीश्वरीं दारिद्र्यं परमं प्राप्य सोचिरान् मृत्युमाप्नुयात् यः पठेत् प्रातरुत्थाय सर्वतीर्थफलं लभेत् यः पठेद्दुभयोः सन्ध्योत् तस्य विघ्नो न विद्यते धारयेद्यः स्वदेहे तु तस्य विघ्नं न कुत्रचित् भूतप्रेतपिशाचेभ्यो भयस्तस्य न विद्यते रणे च राजद्वारे च सर्वत्र विजयी भवेत् सर्वत्र पूजामाप्नोति देवी पुत्र इवक्षितौ एतत् स्तोत्रं महापुण्यं धर्मकामार्थसिद्धिदं यत्र तत्र न वक्तव्यं गोपितव्यं प्रयत्नतः गोपितं सर्वतन्त्रेषु सारात् सारं प्रकीर्तितं सर्वत्र सुलभा विद्या स्तोत्रमेतत् सुदुर्लभं शठाय भक्तिहीनाय निन्दकाय महेश्वरी न्यूनाङ्गे अतिरिक्ताङ्गे क्रूरे मिथ्याभिभाषिणे यत्र तत्र न वक्तव्यं मया तु परिभाषितं दत्त्वा तेभ्यो महेशानि नश्यन्ति सिद्धयः क्रमात् मन्त्रः पराङ्मुखा यान्ति शापं दत्त्वा सुदारुणम् अशुभं च भवेत् तस्य तस्माद्यत्नेन गोपयेत् गोरोचनां कुङ्कुमेन ऊर्जपत्रे महेश्वरी लिखित्वा शुभयोगे च ब्रह्मेन्द्रौ विद्रतौ यथा कुमारीं पूजयित्वा तु देवी सूक्तं निवेद्य च पठित्वा भोजयेद् विप्रान् धनवान् वेदपारगान् मासमेकं पठेद्यस्तु प्रत्यहं नियतः शुचिः दिवा भवेद् भविष्यासि रात्रौ भक्तिपरायणः तस्य सर्वार्थसिद्धिशात् सत्यसत्यं महेश्वरी षट्सहस्रप्रमाणेन प्रत्यहं प्रजपेत् सदा षण्मासैर्वा त्रिभिर्मासैः खेचरो भवति ध्रुवम् अपुत्रो लभते पुत्रम् अधनो धनवान् भवेत् अरोगी बलवास्तस्य राजा च दासतामियात् य एवं कुरुते धीमान् स एव कमलापतिः स एव श्रीमहादेवस्तस्य पत्नी हरिप्रिया बहुना किमिहोक्तेन स्तवस्यास्य प्रसादतः धर्मार्थकाममोक्षं च लभते नात्र संशयः इति ते कथितं देवी त्रैलोक्यमङ्गलाभिधं लक्ष्मीस्तोत्रं महापुण्यं संसारार्णवतारकं ऋजवे सुचरित्राय विष्णुभक्तिपराय च दातव्यं च प्रयत्नेन परमं गोपनं त्विदम्।